श्रुत्वा वधूवाक्यमरं कुमारो हृष्टो भरद्वाजमुनिं प्रणम्य आपृच्छ्य मात्रा सह देवि स त्वां स्मरन् रथेनापपुरं सुबाहोः स्वयं वराहूतमहीभुजां सभां प्रविष्टो हतभीर्निषण्णः कन्याकलापूर्णशशीत्वसावेत् आहुर्जनास्तावभिवीक्षमाणाः वधूश्च दद्दर्शनवर्धितानु रागा स्मरन्ति तव वाक्यसारम् सभां नृपाणामजितेन्द्रियाणां न प्राविशत्सा पितृचोदितापि शङ्काकुलास्ते नृवरा बभूवु रुच्चैर्युधाजित् कुपितो जगाद मादीयतां लोकहितानभिज्ञा वधूरशक्ताय सुदर्शनाय बालोऽयमित्येष मयाश्रमे प्रागुपेक्षितः सोऽत्र रिपुत्वमेति मायं च वध्वा व्रियतां व्रतश्चेत् हन्यामिमं तां च हरेयमाशु श्रुत्वा युधाजित् वचनं नृपाला हितैषिणः केचित् उपेत्य सर्वं सुदर्शनं प्रोचुरतापि धीरः स निर्भयो नैव चचाल देवी एकत्र पुत्री च सुदर्शनश्च युधाजिदन्यत्र बलिसकोपः दन्मध्यगो मंक्षुनृपः सुबाहुर्बद्धाञ्जलिप्राह नृपान् विनम्रः नृपावचो मे शृणुतेह बाला नायाति पुत्री मम मण्डपेऽत्र तत्क्षम्यतां श्वोत्र न्याम्यहं तां याताध्यवो विश्रममन्दिराणि गतेषु सर्वेषु सुदर्शनस्तु त्वां संस्मरन् मातृहितानुसारी सुबाहुना तन्निशितेन दत्तां वधूं यथा विद्युदुवाह देवी प्रातर्युधाजित् प्रबलो विवाह वार्तां निशम्यात्तरुषा ससैन्यः सुदर्शनं मातृवधूसमेतं यात्रोन्मुखं भीमरवो रुरोध ततो रणे घोरतरे सुबाहुः क्लीं क्लीं इति शाणि समुच्चचार तत्राविरासिः समराङ्कणे त्वं सिंहाधिरूढा स्वजानार्तिहन्त्री त्वन्नाम गायन् कथयन् गुणांस्ते त्वां पूजयंश्चात्र नयामि कालं स्वप्नेऽपि दृष्टा न मया त्वमम्बे कृपां कुरु त्वं मयि ते नमोऽस्तु।